श्रीमहाकालीस्तोत्र अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विन्दन्ति देवः जगत् वाग्वादिनीयं सरुत्पोषिणी शत्रुसंहारणीयं वचस्तं किमुच्चाटनीयम् स्वरूपं त्वदीयं न विन्दन्ति देवः इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान्यथार्थप्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यम् स्वरूपं त्वदीयं न विन्दन्ति देवा सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचिते सदा विर्भवस्ते विभवस्ते जपध्यानपूजासुधाधौतपङ्का स्वरूपं त्वदीयं न विन्दन्ति देवा चिदानन्दकन्द हसन्मन्दमन्द शरच्चन्द्रकोटिप्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि दोतयन्तं स्वरूपं त्वदीयं विन्दन्ति देवा महामेघकालि सुरक्तापि शुभ्रा कदाचिद्विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विन्दन्ति देव क्षमास्वापराधं महाभुप्तभावं मयलोकमध्ये प्रकाशीकृतयन् ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विन्दन्ति देवा यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मूते चापि मुक्ति